योपाम् पुष्पम् वेदा पुष्पवान् प्रजावा आन् पशुपान् भवति चन्द्रमावापाम् पुष्पम् पुष्पवान् प्रजावान् पशुमान् भवति य एवम् वेदा योपामायतनम् वेदा आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति योग्नेरायतनम् यो वेदा आयतनवान् भवति आपो अग्नेरायतनम् आयतनवान् भवति यम् वेदा यो वा मायतनम् वेदा आयतनवान् भवति वायुवा वा आयतनवान् भवति यो वायोरायतनम् वेदा आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति य एवम् वेद यो वा वेद आयतनवान् भवति असौ वैतपन्नपामायतनम् आयतनवान् भवति योऽनुष्यतपद आयतनम् वेद आयतनवान् भवति आपो अनुष्यतपद आयतनम् आयतनवान् भवति य एवम् वेद यो वा वेद आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमसायतनम् वेदा आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति य एवम् वेद यो वा वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनम् वेद आयतनवान् भवति आपोवै नक्षत्राणामायतनम् आयतनवान् भवति य एवम् वेदा यो वामायतनम् वेदा आयतनवान् भवति पर्च्यो वा आमायतनम् आयतनवान् भवति यः पर्च्जस्यायतनम् वेद आयतनवान् भवति आपो वै पर्चञ्जस्यायतनम् आयतनवान् भवति य एवं वेद यो वा मायतनम् वेद आयतनवान्भवरि आयतनवान् भवति पामायतनम् आयतनवान्भवरि यस्संवत्सरस्यायतनम् आयतनवान् भवति आहो वै संवत्सरस्यायतनम् आयतनवान् भवति य एवम् वेद यो सुनाहम्प्रतिष्ठे माम् वेद प्रत्येव तिष्ठति ओम् राजाय राजाय प्रसन्नसाहिने नमो वयम् वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु दा गुबेराय वै महाराजाय नमः ॐ शान्तिश्रान्तिश्रान्तिः